काकः ऑलरेडी डाला हुआ है। अब मैं उसको बोलते हुए तबले पे बजाने वाला हूँ। तो चालू करते हैं। नमो नमः, मम नाम आयांशः अस्ति, पिबासित काकः। एकं वनम् अस्ति, वने एकः वृक्षः अस्ति, वृक्षे एकः काकः अस्ति। सर्वत्र उष्णता अस्ति, काकः पिपासितः भवति। सर्वत्र पश्यति, अत्र गच्छति तत्र गच्छति, कुत्रचित् जलं नास्ति। अनन्तरं एकं घटं पश्यति, घटे अल्पं जलम् अस्ति। काकः उपायं चिन्तयति, पाषाणखण्डानि आनयति, आनयति आनयति आनयति, घटे क्षिपति, जलम् उपरि